नमो नमः। पत्राचारद्वारा संस्कृतम् इति पाठ्यक्रमस्य प्रवेशः इति सोपानस्य अनुशिक्षणे स्वागतम्। अधुना वयं षष्ठपाठस्य तृतीयं भागं पठामः। अस्मिन् भागे वयं अव्ययानि इति विषये पठिष्यामः। पूर्वपाठेषु वयं शब्दपरिचयं प्राप्तवन्तः यत् शब्दानां रूपाणि पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे च भवन्ति। यथा पुल्लिङ्गे उत्तमः, स्त्रीलिङ्गे उत्तमा, नपुंसकलिङ्गे च उत्तमम् इति भवति। शब्दानां एकवचने, द्विवचने, बहुवचने इति त्रिषु वचनेषु रूपाणि भवन्ति। यथा बालः, बालौ, बालाः इति प्रथमा विभक्तिः, बालं, बालौ, बालान् इति द्वितीया विभक्तिः इत्यादीनि। एवं शब्दानां विभक्त्यनुसारं वचनानुसारं च भिन्नभिन्नरूपाणि भवन्ति। किन्तु केचन तादृशशब्दाः भवन्ति येषां त्रिषु लिङ्गेषु रूपाणि समानानि भवन्ति, सप्तसु विभक्तिषु रूपाणि समानानि भवन्ति, त्रिषु वचनेषु च रूपाणि समानानि भवन्ति। अर्थात् सर्वत्र प्रयोगे तेषां समानमेव रूपं भवति। एतादृशं पदम् अव्ययम् इति उच्यते। उदाहरणार्थं सायम् इति अव्ययम् अस्ति। अस्य हिन्द्याम् एते अर्थाः भवन्ति सायङ्काल, साञ्झ, शाम इति। अधुना सायम् इति अव्ययस्य कानिचन वाक्यानि पश्यन्तु। सायं भवति, सायं पश्यन्तु, सायम् आरभ्य वृष्टिः भवति, सायं निमित्तं भोजनं निर्माति, सायं भवान् न आगतः। अत्र पञ्चवाक्यानि सन्ति। सर्वत्र सायम् इत्यस्य प्रयोगः कृतः अस्ति। प्रथमवाक्ये सायम् इति पदं प्रथमाविभक्त्यर्थे प्रयुक्तम्। अत्र सायम् इत्यस्य हिन्द्यर्थः शाम इति। सायं भवति इति वाक्यस्य शाम होती है इत्यर्थः। सायं पश्यन्तु इत्यस्मिन् वाक्ये सायम् इति पदं द्वितीया विभक्त्यर्थे प्रयुक्तम्। अस्य हिन्द्यर्थः शाम को इति भवति। सायं पश्यन्तु इत्यस्य अर्थः शाम को देखिए इति भवति। सायम् आरभ्य वृष्टिः भवति इत्यस्मिन् वाक्ये सायम् इति पदं पञ्चमी विभक्त्यर्थे प्रयुक्तम्। अस्य हिन्द्यर्थः शाम से इति भवति। वाक्यस्य अर्थः भवति शाम से वर्षा हो रही है। सायं निमित्तं भोजनं निर्माति। अस्मिन् वाक्ये सायम् इति पदं षष्ठी विभक्त्यर्थे प्रयुक्तम्। यस्य अर्थः शाम के इति भवति। सायं निमित्तं भोजनं निर्माति। अस्य अर्थः शाम के निमित्त भोजन बनाता है। सायं भवान् न आगतः इत्यस्मिन् वाक्ये सायम् इति पदं सप्तमी विभक्त्यर्थे प्रयुक्तम्। अस्य अर्थः शाम में इति भवति। वाक्यस्य अर्थः भवति शाम में आप नहीं आए। पश्यन्तु, सर्वत्र वाक्येषु सायम् इति पदं भिन्नविभक्त्यर्थेषु प्रयुक्तम् अस्ति। सायम् इति शब्दस्य सायं, सायात्, सायस्य, साये एवं रूपाणि न भवन्ति। सर्वत्र सायम् इत्येव अस्ति। अतः येषां पदानां स्वरूपं सर्वत्र समानं भवति तानि पदानि अव्ययानि
इति कथ्यन्ते। अव्ययविषये एषः श्लोकः प्रसिद्धः अस्ति। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्नव्येति तदव्ययम्। अर्थात पुल्लिंग स्त्रीलिंग नपुंसकलिंगेषु प्रथमा द्वितीया तृतीयादि विभक्तिषु एकवचन द्विवचन बहुवचनेषु च येषां रूपेषु परिवर्तनं न भवति, अर्थात रूपाणि समानानि भवन्ति, तानि अव्ययानि भवन्ति। अस्य हिन्द्यर्थः अस्ति तीनों लिंगों में, सभी विभक्तियों में तथा तीनों वचनों में जिस शब्द के रूप में परिवर्तन नहीं होता, अर्थात रूप एक समान होते हैं, उसे अव्यय कहते हैं। अव्यय शब्दाः अनेके सन्ति। कांश्चन अव्यय शब्दान् अत्र हिंदी अर्थेन सह पठामः। यथा च, और, अंतः, अंदर, बहिः, बाहर, दिवा, दिन में, तूष्णीं, चुप, मां, नहीं, इत्थम, इस प्रकार, सर्वदा, हमेशा, पुरा, प्राचीन काल में, अलम, पर्याप्त, किमर्थम, किस लिए, सम्यक, ठीक, चेत, अगर, तो, मंदम, धीरे से, तथा च, और, सर्वत्र, सब जगह, नक्तम, रात में, सायं, शाम में, पुनः, फिर से, शनैः, धीरे, चिरम, लंबे समय के लिए, कदाचित, कभी, उपरि, ऊपर, अधः, नीचे, वृथा, व्यर्थ, सह, साथ, उच्चैः, जोर से, कृते, के लिए। एतेषु अव्ययेषु कुत्र, अन्तः, बहिः, उपरि, अधः, अत्र, तत्र, सर्वत्र, अन्यत्र, एकत्र इति एतादृशानि स्थानवाचकानि अव्ययानि सन्ति। पुरा, इदानीं, अधुना, दिवा, सायं, चिरं, कदा, सर्वदा, अद्य, श्वः इति एतादृशानि अव्ययानि समयवाचकानि भवन्ति। यदा तदा, यत्र तत्र, यदि तर्हि, चेत्, यथा तथा, यद्यपि तथापि, पठित्वा, पठितुम् इति एतादृशानि वाक्ययोजकानि अव्ययानि भवन्ति। कथं, सम्यक्, इति, एवं, इत्थं, पुनः, मा, न, सः, अलम्, शनैः, मन्दं, शीघ्रम् एतादृशानि अन्यानि अव्ययानि अपि सन्ति। अधुना एतेषाम् अव्ययानां वाक्येषु प्रयोगं पश्यामः। यथा कुत्र अर्थात् कहाँ, अन्तः अर्थात् अंदर, बहिः अर्थात् बाहर। वाक्यं यथा वृक्षाः कुत्र सन्ति? उत्तरं भवति वृक्षाः उद्यानस्य अन्तः सन्ति। एवमेव भवनानि कुत्र सन्ति? अस्य उत्तरं भवनानि उद्यानात् बहिः सन्ति। अत्र कुत्र, अन्तः, बहिः एतानि अव्ययानि स्थानस्य कृते प्रयुक्तानि सन्ति। अतः एतानि स्थानवाचकानि अव्ययानि सन्ति। एवमेव मयूरः वृक्षस्य उपरि अस्ति, जनः वृक्षस्य अधः अस्ति, बालकः अत्र अस्ति, वृद्धः तत्र अस्ति, ईश्वरः सर्वत्र अस्ति,
छात्राः एकत्र सन्ति। पश्यन्तु, उपरि, अधः, अत्र, तत्र, सर्वत्र, एकत्र एतानि स्थानवाचकानि अव्ययानि सन्ति। अधुना समयवाचकानि अव्ययानि पश्यामः। यथा कदा अर्थात् कब, पुरा अर्थात् प्राचीनकाल में, इदानीम अर्थात् इस समय, अथवा अब, अधुना इस समय, अथवा अब। वाक्यं यथा महाभारतयुद्धं कदा अभवत्? महाभारतयुद्धं पुरा अभवत्। पाठशालां कदा गच्छति? पाठशालाम् इदानीं गच्छामि। यानं कदा आगतं? यानम् अधुना आगतम्। अत्र कदा, पुरा, इदानीम्, अधुना एतानि अव्ययानि समयं बोधयन्ति। अतः एतानि समयवाचकानि अव्ययानि सन्ति। एवमेव विद्यालये दिवा अध्ययनं भवति। चन्द्रः नक्तम् उदितः भवति। कृषकः प्रातः क्षेत्रं गच्छति। श्रमिकाः सायं गृहम् आगच्छन्ति। मेघाः सर्वदा न वर्षन्ति। अत्र दिवा, नक्तं, प्रातः, सायं, सर्वदा एतानि अव्ययानि अपि समयवाचकानि अव्ययानि सन्ति। अधुना वाक्ययोजकानि अव्ययानि पश्यामः। यथा यदा तदा, जब तब। यदा वसन्तकालः आगच्छति तदा कोकिलः कूजति। यदा धर्मस्य ग्लानिः भवति तदा देवः अवतरति। यदा सूर्यास्तः भवति तदा पक्षिणः नीडं प्रविशन्ति। अवधानेन पश्यन्तु, यदा वसन्तकालः आगच्छति तदा कोकिलः कूजति। अत्र वाक्यद्वयम् अस्ति। वसन्तकालः आगच्छति इति एकं वाक्यं, कोकिलः कूजति इति द्वितीयं वाक्यम्। एतयोः वाक्ययोः योजनेन एकं वाक्यं भवति। यदा वसन्तकालः आगच्छति तदा कोकिलः कूजति इति। अतः अत्र यदा तदा इति अव्ययद्वयं वाक्ययोजकम् अव्ययम् अस्ति। यत्र तत्र, यत्र सूर्यस्य प्रकाशः भवति तत्र अन्धकारः न भवति। यत्र जलं भवति तत्र अग्निः न भवति। यत्र श्रद्धा भवति तत्र ज्ञानं भवति। यत्र संघटनं भवति तत्र शक्तिः भवति। यत्र धर्मः भवति तत्र विजयः भवति। एवं वयम् अव्ययानि, तेषां वाक्यप्रयोगं च पठितवन्तः। एवमेव अन्यानि वाक्ययोजकानि अव्ययानि पश्यन्तु। यथा यदि तर्हि अर्थात् अगर तो। यदि विरामः अस्ति तर्हि त्वम् आगच्छ। यदि पुस्तकम् अस्ति तर्हि प्रदर्शय। यदि कार्यं समाप्तं तर्हि भवान् गच्छतु। यदि अवकाशः भवति तर्हि आगच्छामि। कदाचित् यदि इत्यस्य अर्थे चेत् शब्दस्य अपि प्रयोगः भवति। यथा चेत्, अगर। कार्यं समाप्तं चेत् भवान् गच्छतु। अधुना यावत् तावत्, जितना उतना। यावत् शीघ्रम् अश्वः धावति तावत् शीघ्रं मूषकः न धावति। यावत् मूल्यं सुवर्णस्य तावत् मूल्यं रजतस्य नास्ति। यावत् भवान् पठति तावत् अहं न पठामि। यावत् शैत्यम् उत्तरभारते भवति तावत् शैत्यं दक्षिणभारते न भवति। अधुना यथा तथा अर्थात्
जैसा वैसा, यथा राजा तथा प्रजाः। यथा भवान् प्रयत्नं करोति तथा फलं प्राप्नोति। त्वं यथा वदसि तथा एव भवतु। यथा श्रेष्ठः आचरति तथा जनाः अपि आचरन्ति। यद्यपि तथापि, फिर भी, यद्यपि विभीषणः अग्रजं त्यक्तवान् तथापि न अयम् अधर्मः। यद्यपि अहं सम्भाषणं करोमि तथापि मम तृप्तिः नास्ति। यद्यपि तस्य समयावकाशः अस्ति तथापि सः न आगच्छति। अलसाः यद्यपि दृढकायाः भवन्ति तथापि ते कार्यं न कुर्वन्ति। अधुना च इति अव्ययम्। च अर्थात् और। वाक्यं यथा श्यामः विद्यालयं गच्छति, मोहनः विद्यालयं गच्छति, राजेशः विद्यालयं गच्छति। एतेषां वाक्यानां योजनेन वाक्यं भवति श्यामः, मोहनः, राजेशः च विद्यालयं गच्छन्ति। अर्थात श्याम, मोहन और राजेश विद्यालय जाते हैं। पश्यन्तु, अत्र च इति अव्ययं सर्वेषां पदानाम् अन्ते अस्ति। श्यामः, मोहनः, राजेशः च इति। अत्र श्यामः, मोहनः च राजेशः इति न भवति। एवमेव च अव्ययस्य अन्यवाक्यानि पश्यन्तु। रामः, सीता च वनं गच्छतः। रामः, लक्ष्मणः, सीता च वनं गच्छन्ति। बालकः पुस्तकं, समाचारपत्रं च पठति। माता रोटिकां, सूपम्, ओदनं, शाकं च पचति। पश्यन्तु, अपि इति अव्ययम् अस्ति। अपि अर्थात् भी। यथा गायकः गीतं गायति, गायकः हारमोनिकं वादयति। अनयोः वाक्ययोः एकं वाक्यं भवति। गायकः गीतं गायति, हारमोनिकम् अपि वादयति। अत्र वाक्ययोजनाय अपि इति अव्ययम् अस्ति। एवमेव महिला भोजनं पचति, दूरदर्शनम् अपि पश्यति। अहं ग्रामं गच्छामि, भवानपि आगच्छतु। त्वं गीतां पठसि, रामायणम् अपि पठ। रमेशः पुस्तकं पठति, भवानपि पठतु। एतेषु वाक्येषु अपि इति अव्ययं वाक्ययोजनाय अस्ति। अधुना पठित्वा, लिखित्वा, पठितुं, लेखितुम् एतानि क्त्वातुमुन्नन्तानि अव्ययानि सन्ति। एतेषाम् अव्ययानां चर्चा अग्रिमपाठेषु विस्तरेण भविष्यति। एवं वयं वाक्ययोजकानि अव्ययानि पठितवन्तः। अधुना अन्येषाम् अव्ययानां वाक्यप्रयोगं पश्यामः। यथा कथम् इत्युक्ते कैसा, कैसी अथवा कैसे। सम्यक् अर्थात् ठीक। वाक्यं यथा अध्यापकः छात्रं पृच्छति, भवान् कथमस्ति? छात्रः वदति, अहं सम्यक् अस्मि। एवं कथम् इति अव्ययं सर्वदा प्रश्नस्य कृते प्रयुज्यते। सम्यक् इति अव्ययं प्रायः उत्तरस्य कृते प्रयुज्यते। अन्यानि वाक्यानि पश्यन्तु। बालकः मित्रं पृच्छति, चित्रं कथमस्ति? मित्रं वदति, चित्रं सम्यक् अस्ति। एवमेव भोजनं कथमस्ति? भोजनं सम्यक् अस्ति। एतादृशवाक्येषु कथं, सम्यक् इति अव्यययोः प्रयोगः भवति। अधुना एवम्, इत्थम् इति पश्यामः। एवम् इत्यस्य हिन्द्यर्थः ऐसा, इस प्रकार इति अस्ति।
इत्थम् इत्यस्यापि हिन्द्यर्थः ऐसा, इस प्रकार इति अस्ति। एतयोः वाक्यप्रयोगं पश्यन्तु। गृहम् एवमस्ति वा? आम्, एवम् अस्ति। भवान् इत्थम् उक्तवान्? आम्, अहम् इत्थम् उक्तवान्। त्वया एवं न वक्तव्यम्। पुनः इति एकम् अव्ययम् अस्ति। अस्य अर्थः फिर अथवा दुबारा इति भवति। अस्य वाक्ये प्रयोगः एवं भवति, अहं पुनः पठामि। भवान् पुनः वदतु। अहं पुनः पश्यामि इत्यादीनि वाक्यानि। अधुना मा न, मा अर्थात् मत् अथवा नहि, न अर्थात् मत् अथवा नहि। यथा कोलाहलं मा करोतु, असत्यं मा वदतु, अग्निं न स्पृशतु। एवं मा न इति अव्ययद्वयं सर्वदा निषेधार्थे एव प्रयुज्यते। अधुना सः अलम् इत्यनयोः अव्यययोः विषये पश्यामः। सः इत्यस्य अर्थः साथ इति भवति। अलम् इत्युक्ते पर्याप्तम् इति भवति। अधुना एतयोः वाक्यप्रयोगं पश्यामः। भवान् मया सह आगच्छतु। त्वया सह कः आगच्छति? मया सह भवानेव आगच्छतु। अलम्, मम भोजनम् अलम्। अलम् कोलाहलेन, भवते दानाय अलम् इत्यादि प्रयोगः अस्ति। अधुना शनैः मन्दं शीघ्रम्। शनैः अर्थात् धीरे से, मंदम अर्थात धीरे से, शीघ्रम अर्थात तेजी से अथवा जल्दी से। यथा कच्छपः शनैः चलति, शशकः शीघ्रं चलति, पिपीलिका मंदं चलति, अश्वः शीघ्रं चलति। अत्र शनैः मंदम् इति अव्ययद्वयं समानार्थकम् अस्ति। एवं वयं शनैः मंदं शीघ्रम् एतेषाम् अव्ययानां प्रयोगं दृष्टवन्तः। एवमेव अन्येषाम् अव्ययानां प्रयोगं स्वयं कुर्वन्तु। एवं वयम् अव्ययानि तेषां प्रयोगं च पठितवन्तः। अस्मिन् पाठे अस्माभिः पठितं यत् येषां शब्दानां स्वरूपं सर्वत्र समानं भवति ते शब्दाः अव्ययानि इति कथ्यन्ते। अव्ययानि अनेकविधानि भवन्ति। कानिचन अव्ययानि स्थानवाचकानि भवन्ति। यथा अत्र, कुत्र, अन्तः, बहिः इत्यादीनि। कानिचन अव्ययानि समयवाचकानि भवन्ति। यथा पुरा, इदानीं, अधुना इत्यादीनि। कानिचन अव्ययानि वाक्ययोजकानि सन्ति। यथा यदा तदा, यदि तर्हि इत्यादीनि। एतावता अस्माभिः अव्ययानि इति पाठः पठितः। अग्रिमपाठे पुनः मिलामः। धन्यवादः।